ହ୍ୟାଲୋ ହାଏ, ନମସ୍କାର। ଆଜି ଆମର କ'ଣ ହେଉଛି? କାଳୀ ପୂଜା। ଆମର ଭାଇନା ତ ପୂଜାକୁ ଯାଉନାହାନ୍ତି ବହୁତ। ମୁଖ୍ୟ ଡ୍ରାଇଭର। कृष्णाय स्वाहा, ध्वजाय स्वाहा, राधाकृष्णाय स्वाहा, दामोदराय स्वाहा, केशवाय स्वाहा, माधवाय स्वाहा, पुण्डरीकाख्याय स्वाहा। ॐ विष्णवे स्वाहा, दुर्गामाधवाय स्वाहा, जगन्नाथ बलभद्राय स्वाहा। पिताभियाहुति सन्तुष्टं भव। ॐ असि ॐ प्राकाले चन्द्रकुण्डधवलं लौकीयते न प्रभा। ଏଇଟା ଆମର ସାର୍ ଭୋଗ।